नमः। मम नाम सुमेधः अंकुशः कुलकर्णी। अहं प्रथमकक्षायां पठामि। मम कथायाः नाम मूषकः अनुचरः। कश्चन महाराजः आसीत्। तस्य प्रासादे कश्चन वानरः आसीत्। स वानरः महाराजस्य अतीव विश्वासपात्रः अनुचरः। अतः राजभवने सर्वत्रापि तस्य प्रवेशः अनुमतः आसीत्। एकदा महाराजः अन्तःपुरे निद्रां कुर्वन् आसीत्। तदा वानरः तत्र आगतवान्। स निद्रां तस्य महाराजस्य समीपं गत्वा व्यजनेन वीचनम् आरब्धवान्। अत्रान्तरे महाराजस्य वक्षस्थले एका मक्षिका उपविष्टा। वानरः व्यजनेन तां दूरीकर्तुं पुनः प्रयत्नं कृतवान्, तथापि मक्षिका ततः दूरं न गता। तदा स स्वभावचपलः मूर्खः वानरः कुपितः सन् तीक्ष्णं खड्गं गृहीत्वा तस्य उपरि प्रहारं कृतवान्। मक्षिका उड्डीय ततः आगता। खड्गप्रहारेण महाराजस्य वक्षस्थलं विदीर्णं जातं। तेन महाराजः मृतः अभवत्। अतः उच्यते मूर्खः अनुचरः अपि न रक्षणीयः।